वास्तविकः पुत्रः। कस्मिंश्चित् ग्रामे काचित् वृद्धा आसीत्। सा ग्रामस्य पार्श्वे विद्यमानस्य अरण्यस्य पार्श्वे एकस्मिन् लघुकुटीरे वासं करोति स्म। सा प्रतिदिनं वनं गत्वा ततः पर्णानि दीर्घतृणानि च आनयति स्म। पर्णैः भोजनपात्राणि, तृणैः मार्जनीः च सज्जीकरोति स्म सा। तानि विक्रीय प्राप्तेन धनेन जीवनं यापयति स्म च। यद्यपि तस्याः पुत्रः आसीत्, तथापि सः सर्वथा निष्प्रयोजकः आसीत्। मातुः साहाय्यं किञ्चिदपि न करोति स्म सः। सर्वदा धनार्थं मातरं पीडयति स्म। अलसः सन् सर्वत्र अटति स्म। मातुः विषये चिन्ता एव न आसीत् तस्य। एकदा सः मात्रा सह कलहं कृत्वा गृहं त्यक्त्वा गतवान्। गच्छता कालेन सा वृद्धा शक्तिहीना सती गृहकार्यं कर्तुम् अपि असमर्था जाता। तथापि सा दैनन्दिककार्यं तु न परित्यक्तवती। एकदा अरण्यं गता सा आतपस्य कारणात् प्रज्ञाशून्या अभवत्। तस्मिन् एव समये एकः युवकः कुतश्चित् तत्र आगतवान्। सः पतितां वृद्धां दृष्टवान्। दयार्द्रः सः समीपस्थात् सरोवरात् जलम् आनीय तस्याः मुखे सिञ्चनं कृत्वा ताम् उत्थापितवान्। वृद्धा मन्दम् उत्थाय कः भवान् इति पृष्टवती। तदा सः युवकः, अम्बा, अहं कश्चन अनाथः अस्मि। बाल्ये एव मम मातापितरौ दिवङ्गतौ। कोऽपि प्रीत्या व्यवहरन् मां स्वगृहसदस्यं भावयेत् वा इति पश्यन् सर्वत्र अटन् अस्मि इति उक्तवान्। वृद्धा उत्थाय तृणानां बन्धं शिरसि स्थापयितुम् उद्युक्ता। तदा सः युवकः तं बन्धं स्वीकृत्य, अम्ब चलतु, अहम् एतत् गृहं प्रापयामि इति उक्तवान्। गमनानन्तरं सा वृद्धा, यावत् अन्यत्र स्थलं न लभ्यते तावत् भवान् अत्रैव वासं करोतु इति तम् उक्तवती। सः कुत्रापि न गतवान् एव। तया सह वासं कुर्वन्, तस्याः कार्यं कुर्वन् च तत्रैव वासं कृतवान्। वृद्धा तं पुत्रवत् एव पश्यति स्म। वृद्धा पर्णानां मूलकानां वा निमित्तं कदाचित् एव अरण्यं गच्छति स्म। अन्यानि सर्वाणि कार्याणि युवकः एव करोति स्म। तत्कारणतः व्ययस्य अनन्तरम् अपि किञ्चित् धनम् अवशिष्यते स्म प्रतिदिनम्। अतः गृहे किञ्चित् धनं सञ्चितम् अभवत्। अथ कदाचित् वृद्धायाः पुत्रः कुतश्चित् गृहम् आगतवान्। गृहस्य परिस्थितिः इदानीं सम्यक् अस्ति इति सः ज्ञातवान्। अतः सः धनार्थं मातरं पीडितवान्। एकं नाणकम् अपि न दास्यामि भवते इति दृढस्वरेण उक्तवती वृद्धा। तदा तेन आगन्तुकयुवकेन सह एतस्याः पुत्रः कलहम् आरब्धवान्। एतं कथञ्चित् गृहात् बहिः प्रेषयामि चेत् माता मयि एव प्रीतिमती भविष्यति इति तस्य चिन्तनम् आसीत्। एतत् ज्ञात्वा वृद्धा कदाचित् एकम् उपायं कृतवती। तयोः अनुपस्थितौ धनं सर्वं गोपयित्वा सर्वाणि वस्तूनि इतस्ततः क्षिप्त्वा उच्चैः रोदनं कुर्वती सा गृहस्य पुरतः उपविष्टवती। तावती काले तस्याः पुत्रः आगतवान्। सः सर्वं दृष्ट्वा ताम् उद्दिश्य, भवती महामूर्खा अस्ति। यतः भवती मह्यं धनं न दत्तवती, अतः इदानीं सर्वनाशः अभवत्। भवत्याः मुखदर्शनम् अपि पापाय एव। इतः परं किम् अत्र स्थित्या? एकं क्षणम् अपि अत्र न तिष्ठामि अहम् इति उक्त्वा ततः वेगेन निर्गतवान्। तावता तत्र आगतः पालितपुत्रः वृद्धायाः सान्त्वनं कुर्वन्, अम्ब, रोदनं मा करोतु, धनं गतं चेत् चिन्ता मास्तु, पुनः सम्पादयाम इति उक्तवान्। तदा सा वृद्धा, धनं नागतं वत्स, सः मूर्खः गतवान् तावदेव। एतस्मात् कारणात् तस्य पीडनात् मुक्तिः प्राप्ता। धनं सुरक्षितम् अस्ति।
सः मम पुत्रः दिवङ्गतः इति अहं भावयामि। भवान् एव मम पुत्रः इति वदन्ती तं प्रेम्णा आलिङ्गितवती। कथा समाप्ता।